भूष्णोहस्ताभ्यां प्रतिगृह्णामि। ओम क्षेत्रस्य पदना वैगुंहितेने विजयामसे कामशंभोषत्वासुनो मृडाति दृशे। అమ్మా, ఈ తాలిబొట్టు తీసుకెళ్లి అందరి వద్ద ఆశీర్వాదం తీసుకురండి. ओम सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्री लक्ष्मी नारायणस्य सावधान श्रीरामपत्नी जनकस्य पुत्री सीतांगना सुंदर कोमलांगी भूगर्भजाता भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्री लक्ष्मी नारायणस्य सावधान तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रिगुं स्मरामि। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायणस्य सावधान श्रीरामपत्नी जनकस्य पुत्री सीतांगना सुन्दरकोमलांगी भूगर्भजाता भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायणस्य सावधान लक्ष्मीशो भुवनत्रये निवसतो देवान् मनुष्योरगान् संस्थातुं करुणानिधिः करुणया मार्ताण्डवं शेययोः कौशल्यानि च गर्भसम्भवभृते जन्मन्यसाधारणे जाते श्रीरघुनायकस्य जनकं ध्येयातितं मङ्गलम्। सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायणस्य सावधान ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवं ध्रुवेण हविषा तस्मै देवा अतिब्रुवन् अयं च ब्रह्मणस्पतिः माङ्गल्यधारणमुहूर्तः शुभमुहूर्तो ओम भूस्वाहा अग्नयेदन्नमः ओम भुवस्वाहा वायुवेदन्नमः ओम सुवस्वाहा सूर्यायेदन्नमः ओम भूर्भुवस्सुवस्वाहा प्रजापतयेदन्नमः ओम देवस्य त्वासवतप्रसवेश्विनोर्बाहुभ्यां भूष्णोहस्ताभ्यां प्रतिगृह्णामि। ओम क्षेत्रस्य पदना वैगुंहितेने विजयामसे कामशंभोषत्वासुनो मृडाति दृशे। ओम यत इंद्र भयामहे तुधो न भयं कृते मांगल्य गौरी देवताभ्यो नमः सर्वोपचार पूजां समर्पयामि। స్వామి, వచ్చి తాళిని మీ చేతులతో ఇవ్వండి. भद्रं कर्णेभिः देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनोभिः व्यशेम देवहितं यदायुः सविता पश्चातात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुमतु सर्वदातिं सविता नो राजतां दीर्घमायुः नमो नमो भवति जायमानान्हाङ्गेतुर्षसामेत्यग्रे भागं देवेभ्यो ददात्यायन् प्रचन्द्रमास्तरद दीर्घमायुः
नवो नवो भवति जायमानोऽह्नाङ्गे दुर्षदामेत्यग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्द्र इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् గట్టి మేడం మాంగళ్యం తంతునా నేనా మమ జీవన హేతునా కంఠే బధ్నామి శుభగే త్వం జీవ శరదాం శతం మాంగళ్యధారణ ముహూర్త శుభముహూర్తస్తో శుభముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణామత్యంత ఆనుకూల్యతా ఫల సిద్ధిరస్తో ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంద్ర ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం ధ్రువం ధ్రువేణ హవిషా తస్మై దేవాయ ప్రపన్న మగ